श्री हनुमते नमः। अथ श्री विभीषण कृतं श्री हनुमत स्तोत्रम्। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीराम भक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवशक्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलन्तकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ते घातच्छतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरोघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्राशस्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामज्ञालोकरक्षिणे ये ग्रामस्थितायाथ रक्षो भूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्ते धराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वामयाज्ञात्पार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ते हनुमत्स्तव पाठतः। सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा। विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थितः। ॐ शनैश्चरः स्वधाकारे छाया भूसूर्यनन्दनः
मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते 12 नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः 12 नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवशक्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलन्तकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ते घातच्छतविनाशिने रक्षोघ्नाय रिपुघ्नाय
भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामज्ञालोकरक्षिणे ते ग्रामस्थितायाथ रक्षो भूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्ते धराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यर्थाघ्नाय सर्वक्लेशहराय च स्वामयाज्ञात्पार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ते हनुमत्स्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थितः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां
शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवशक्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलन्तकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ते घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्राशस्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामज्ञालोकरक्षिणे ये ग्रामस्थितायाथ रक्षो भूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्ते धराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्ते रताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वामयाज्ञात्पार्थसङ्ग्राम शङ्खे सञ्जयधारिणे
भक्तान् दिव्यवादेषु संग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंह व्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याघ्रौ विषे स्थावर जंगमे राजशस्त्रभये चोग्रे तथा ग्रह भयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंप्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ते हनुमत्स्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थितः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं
मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवशक्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलन्तकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ते घातच्छतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरोघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्राशस्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामज्ञालोकरक्षिणे ये ग्रामस्थितायाथ रक्षो भूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्ते धराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्ते रताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वामयाज्ञात्पार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ते हनुमत्स्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थितः। ॐ शनैश्चरः स्वधाकारे
छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलाश्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवशक्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेद लङ्काप्रासादभञ्जिने ज्वलन्तकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ते घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय
भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामज्ञालोकरक्षिणे ये ग्रामस्थितायाथ रक्षो भूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्ते धराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वामयाज्ञात्पार्थसङ्ग्राम शङ्खे सञ्जयधारिणे भक्तान् दिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे सङ्ग्रामे भये घोरे महावने सिंह व्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ते हनुमत्स्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थितः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां
शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान् गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः।